बहुलाम्बे करोत्वन्नां पयोरेतो अस्मासु दत्ता रात्रि पार्थिवक्तोरनः विदुरप्रायिरामभिः देवः सदाग्गो विबृहतिं विजिष्ठत आत्मवेदं वर्तते तमः चन्द्रमा मनसो जातश्चक्षो सूर्यो अजायत रुद्रात्मा यश्च प्राणश्च मुखनिरजायत अग्निर्ज्योतिर्ज्योतिरग्निः स्वाहा सूर्योज्योतिर्ज्योतिः सूर्यः स्वाहा अग्निर्वर्ज्योतिर्वर्जः स्वाहा सूर्योर्वर्ज्योतिर्वर्जः स्वाहा ज्योतिः सूर्यः सूर्योज्योतिः स्वाहा कर्पूरगौरां करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि त्वमेव माता च पिता त्वमेव बन्धो च सखा त्वमेव वेद्या द्रविणां त्वमेव सर्वं मम देव मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः जयन्ती मङ्गलकाली भद्रकाली कपालिनी सर्वक्षमा दिवा रात्रि स्वाहा स्वधा नमोऽस्तुते स्वाहा स्वधा नमोऽस्तुते जलेन शीतलीकरणां पुष्पैः देव्याभिवन्दनाम् आराधिक्यनिवेदनम् आराधिक्यग्रहणाम् स्तौ प्रक्षाल्य मन्त्रपुष्पाञ्जलिः हरिदीपोन्मादिरते नाजतजामायाज तदेवास्तानि धर्माणि प्रथमान्या नादेहनाकं महिमानः सचन्दजकरमूर्ते साध्याः सन्ति देवाः ॐ राजाधिराजाय प्रसह्यनायिने नमो वयं वै श्रवणाय कुर्महे समे कामानि कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ वृषवातश्चक्षुरुगवृषवातो वृषवातो वृषवातस्पात सम्बाहुर्यान् भवति सम्पातकरैर्यावा भूमिदानाय देव एकः ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् ॐ
पुष्पाञ्जलिं समर्पयामि नमस्करोमि यानि कानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तो प्रदक्षिणां पदे पदे नमः सर्वहितार्थायै जगदाधारहेतवे साष्टाङ्गोऽयं प्रणामस्ति प्रयत्नेन मया कृतः साष्टाङ्गवद्गारान् समर्पयामि नमस्करोमि अथ प्रार्थना या श्री स्वयं सुकृतिना भवनेश्वरलक्ष्मी आपात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां गुरुजना प्रभवस्य लज्जा पूर्वक अनंत कोटि नमस्कारान् समर्पयामि नमस्करोमि धर्म की धर्म का प्राणियों में विश्व का गौ माता की सत्य सनातन धर्म की सदगुरुदेव भगवान की तुलसी मैया की